व्यापारं चतुराननैकविहृतौ व्याकुर्वती कुर्वती। रुद्राक्षग्रहणं महेशि सततं वागूर्मिकल्लोलिता। उत्फुल्लं धवलारविन्दमधरि कृत्य स्फुरन्ती सदा। श्रीकामाक्षी सरस्वती विजयते त्वन्मन्दहासप्रभा। कर्पूरद्युतितस्करेण महसा कल्माषयत्याननम्। श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोऽपि ते। आलिङ्गत्यतिपीवरां स्तनतटिं बिम्बाधरं चुम्बती। प्रौढं रागभरं व्यनक्ति मनसो धैर्यं धुनीतेतराम्। वैशद्येन च विश्वतापहरण क्रीडापटीयस्तया। पाण्डित्येन पचेळिमेन जगतां नेत्रोत्सवोत्पादने। कामाक्षी स्मितकन्दलैस्तव तुलमारोढुमुद्योगिनी। ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्नादसां। लावण्यां वृजिनी मृणालवलयै शृङ्गारगन्धद्विपग्रामण्या। श्रुतिच्चामरैस्तरुणिम स्वराज्यबीजाङ्कुरैः। आनन्दामृतसिन्धुवीचिपृषतैः हास्याब्जहंसैस्तव। श्रीकामाक्षी मथानमन्दहसितैः मत्कं मनः कल्मषम्। उत्तुङ्गस्तनमाण्डलीपरिचलन्माणिक्यहारच्छटा। चञ्चच्छोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती। या वैदग्ध्यमुपैति शङ्करजटा कान्तारवाटीपता। स्वर्वापि पयसस्मितद्युतिरसौ कामाक्षि ते मञ्जुला। सन्नामैकजुषा जनेन सुलभं सन्तोषयन्ती शनैः। उत्तुङ्गस्य चिरादनुग्रहतरोरुत्पत्स्यमानं फलम्। प्राधम्येन विकस्वरा कुसुमवत् प्रागल्भ्यमभ्येयुषी। कामाक्षी स्मितचातुरी तव मम क्षेमङ्करी कल्पताम्। धानुष्काग्रसरस्य लोलकुटिलभ्रूलेखया बिभ्रतो। लीलालोकशिलीमुखं नववयन् साम्राज्यलक्ष्मीपुषः। जेतुं मन्मथमर्दिनं जननि ते कामाक्षि हासस्वयं। वल्गुर्विभ्रमबुभृतो वितनुते सेनापतिप्रक्रियाम्। यन्नाकम्पतकालकूटकबलीकारे चुचुम्बेन यद्। ग्लान्या चक्षुषि रूक्षिता नलशिखे रुद्रस्य तत्तादृशम्। चेतो यत्प्रसवं स्वरज्वरशिखि ज्वालेन लेलिह्यते। तत्कामाक्षी तव स्मितां सुकणिका हेलाभवं वैभवम्। सम्भिन्नेव सुपर्वलोकतटिनी वीचीचयैर्यामुनैः। सम्मिश्रेव शशाङ्कदीप्तिलहरि नीलैर्महानीरदैः। कामाक्षी स्फुरिता तव स्मितरुचिः कालाञ्जनस्पर्धिना। काळिम्ना कचरोचिषां व्यतिकरे काञ्चिद्दशामश्नुते। जानीमो जगदीश्वरप्रणयिनि त्वन्मन्दहासप्रभम्। श्रीकामाक्षी सरोजिनीमभिनवां एषा यतः सर्वदा। हास्येन्दोरवलोकने पशुपतेरभ्येति सम्फुल्लतां। तन्द्रालुस्तव भाव एव तनुते तद्वैपरीत्यक्रमम्। यान्ती लोहितमानमभ्रतटिनी धातुच्चटाकर्धमैः। भान्ति बालगभस्तिमालिकिरणैर्मेघावली सारदी। बिम्बोष्टद्युतिपुञ्जचुम्बनकला शोणायमानेन ते कामाक्षी स्मितरोचिषा समदसामारोढुमाकाङ्क्षते। श्रीकामाक्षी मुखेन्दुभूषणमिदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिग्मताम्। शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं श्वेतं किञ्च तथा यथा मलिनतां धत्ते च मुक्तामणिः। त्वन्मन्दस्मितमञ्जरीं प्रसुमरां कामाक्षि चन्द्रातपं सन्तः सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते। अस्माकं न धुनोति तापमधिकं धुनोति नाभ्यन्तरं ध्वान्तं तत्खलु दुःखिनो वयमिदं केनीति नो विद्महे। नम्रस्य प्रणयप्ररूढकलहच्छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणे कामाक्षि रागेण ते। बन्धूकप्रसवश्रियं जितवतो बंहीयसीं तादृशीं बिम्बोष्टस्य रुचिं निरस्य हसितज्योत्स्नावयस्यायते। मुक्तानां परिमोचनं विदधत तत्प्रीतिनिष्पादिनी भूयो दूरत एव धूतमरुतस्तत्पालनं तन्वती। उद्भूतस्य जलान्तरादविरतं तद्धूरतां जग्मुषीं कामाक्षी विचमञ्जरी तव कथं कम्बोस्तुलामश्नुते। श्रीकामाक्षी तव स्मितद्युतिझरी वैदग्ध्यलीलायितं पश्यन्तोऽपि निरन्तरं सुविमलं मन्या जगन्मण्डले। लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातन्वते। मन्दाक्षं विरहय्य मङ्गलतरं मन्दारचन्द्रादयः। क्षीराद्भेरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षी वलक्षिमोदयनिधे किञ्चिद्भिदां ब्रूमहे। एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित्पुरा सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरीं। श्रीकाञ्चीपुररत्नदीपकलिकेतान्येव मेनात्मजे चाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे। कम्पातीरकुटुम्बनाक्रमकला चुञ्चूनि चञ्चूपुटैः नित्यं यानि तव स्मितेन्दुमहसाम् आस्वादमातन्वते। शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रधां धूनयन् नैर्मल्यं परमं गतोऽपि गिरिशं रागाकुलं चारयन्। लीलालापपुरःसरोऽपि सततं वाचं यमान् प्रीणयन् कामाक्षी स्मितरोचिषां तव समुल्लासः कथं वर्ण्यते। श्रोणीचञ्चलमेखलामुखरितं लीलागतं मन्थरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचनं यद्वैदग्ध्यमुखेन मन्मदरिपुं सम्मोहयत्यञ्जसा। श्रीकामाक्षी तव स्मिताय सततं तस्मै नमस्कुर्महे। श्रीकामाक्षी मनोज्ञमन्दहसितज्योतिष्प्ररोहे तव स्फीतस्वेतिमसार्वभौमसरणि प्रागल्भ्यमभ्येयुषी। चन्द्रोऽयं युवराजतां कलयते चेटीधुरं चन्द्रिका सुधा सा च सुधाझरी सहचरी साधर्म्यमालम्बते। ज्योत्स्ना किं तनुते फलं तनुमतां मौष्ण्यं प्रशान्तिं विना। त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षिरोचिष्णुना। सन्तापो विनिवार्यते नववचः प्राचुर्यमं पूर्यते। सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते। वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्दुक्ष्यते। ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्त्यैव सम्पद्यते। स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते। कामाक्ष्याः स्मितदीदितेर्विसदिमा नैसर्गिको भासते। प्राकाश्यं परमेश्वरप्रणयिनि त्वन्मन्दहासश्रिया। श्रीकामाक्षी मम क्षिणोतु ममता वैचक्षणीमक्षयां। यद्भीत्येव निलीयते हिमकरो मेघोदरे सुक्तिकागर्भे। मौक्तिकमण्डली च सरसि मध्ये मृणाली च सा। हेरम्बे च गुहे च हर्षभरितं वात्सल्यमं पूरयन्। मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयन्। आनाम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालया। कामाक्षी स्मितमञ्जसा तव कथं कारं मया कथ्यते। सङ्क्रुद्धद्विजराजकोऽप्यविरतं कुर्वद्विजयसङ्गमम्। वाणीपद्धतिदूरगोऽपि सततं तत्साहचर्यं वहन्। अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिं। श्रीकामाक्षी तव स्मितामृतरसस्यन्दो मयि स्यन्दताम्। श्रीकामाक्षी महेश्वरे निरुपमप्रेमाङ्कुरप्रक्रमम्। नित्यं यः प्रकटीकरोति सहजा मुन्निद्रयन् माधुरीं। तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां। तन्मूर्ध्रासुरनिम्नगां च कलिकाम् इन्दोश्च तां निन्दति। ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकरा। ये वै सद्यदशा विशेषसुभगास्ते मन्दहासाङ्कुराः। कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वतां। वाणीगुम्फनडम्बरे च हृदये कीर्तिप्ररोहे च मे। कामाक्ष्या मृदुलस्मितांसुनिकरा दक्षान्तके वीक्षणे। मन्दाक्षग्रहिला हिमद्युतिमयूखाक्षेपदीक्षाङ्कुराः। दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुडा द्राक्षाभवं वाक्षु मे। सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः। जात्या शीतलशीतलानि मधुराण्येतानि पूतानि ते। गङ्गानीव पयांसि देवि पटलान् अल्पस्मितज्योतिषाम्। येन पङ्कपरम्परामलिनता एकाम्रनाथप्रिये। प्रज्ञानात् सुतरां मदीयदिषणां प्रक्षालयन्तु क्षणात्। अश्रान्तं परितन्त्रितः पशुपतिस्त्वन्मन्दहासाङ्कुरैः। श्रीकामाक्षी तदीयवर्णनमता सङ्गेन शङ्कामहे। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः। वैकुण्ठैरवकुण्ठनं च कुरुते धूली च यैर्भास्मनैः। श्रीकाञ्चीपुरदेवते मृदुवच सौरभ्यमुद्रास्पदम्। प्रौढप्रेमलता नवीनकुसुमं मन्दस्मितं तावकम्। मन्दं कन्दळति प्रियस्य वदना लोके समाभाषणे श्लक्ष्णे कुट्मलति प्ररूढपुलके चाश्लेषणे फुल्लति। किन्त्रैस्रोतसमम्बिके परिणितं स्रोतश्चतुर्धं नवं पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः। किं सित्त्वन्निकटं गतं मधुरिमाभ्यासाय नव्यं पयः श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम्। भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवीविभ्रमसन्ततेः पशुपतेः सौदीदृशां वारणा। जीवातुर्मदनश्रियस्य शिरुचेरुच्चाटनी देवता श्रीकामाक्षी गिरामभूमिमयते हासप्रभा मञ्जरी। सूतिस्वेतिमकन्दळस्य वसति शृङ्गारसारश्रियः पूर्तिसूक्तिझरी रसस्य लहरि कारुण्यपाथोनिधेः। वाटिकाचन कौसुमी मधुरिमा स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षी ममास्तु मङ्गलकरी हासप्रभा चातुरी। जन्तूनां जनिदुःखमृत्युलहरि सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुजो नित्योदयं बिभ्रतः। श्रीकामाक्षी विसृत्वरा इव करा हासाङ्कुरास्ते हठाद् आलोकेन निहन्युरन्धतमसा स्तोमस्य मे सन्ततिम्। उत्तुङ्गस्तनमण्डलस्य विलसल्लावण्यलीला नटी रङ्गस्य स्फुटमूर्ध्वसीमनिमुः प्राकास्यमभ्येयुषी। श्रीकामाक्षी तव स्मितद्युतिततिर्बिम्बोष्टकान्त्याङ्कुरैः चित्राविद्रुवमुद्रितां वितनुते मौक्तिं वितानश्रियम्। स्वाभाव्यात् तव वक्त्रमेव ललितं सन्तोषसम्पादनं शम्भो किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम्। अम्भोजं स्वत एव सर्वजगतां चक्षुः प्रियं भावुकं श्रीकामाक्षी स्फुरुते शरद्विकसिते कीदृग्विधं भ्राजते। पुंभिर्निर्मलमानसैर्विदधते मैत्री दृढं निर्मलां कर्तुं कर्मलयञ्च निर्मलतरां कीर्तिं लभन्तेतरां। सूक्तिं पक्ष्मलयन्ति निर्मलगुणां यत्तावकसेवकाः तत्कामाक्षी तव स्मितस्य कलया नैर्मल्यसीमानिधेः। आकर्षन्नयनानि नाकिसदसां शैत्येन संस्तम्भयः इन्दुं किञ्च विमोहयन् पशुपतिं विश्वातिमुच्चाटयन्। हिंसं संस्तुतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षी मदीयमानसतमो विद्वेषणे चेष्टताम्। क्षेपीय क्षपयन्तु कल्मषभयान् अस्माकमल्पस्मित ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः। पीडाकर्मठकर्म घर्मसमयव्यापारतापानल श्रीपाता नवहर्षवर्षणसुधा स्रोतस्विनी सीकरा। श्रीकामाक्षी तव स्मितैन्दवमः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभम्। दौर्गत्यप्रसरस्तमः साधर्यमाबिभ्रते सर्वं कैरवसाहचर्यपदवीरीतिं न दत्ते पदम्। मन्दारादिषु मन्मधारि महिषी प्राकास्य रीतिं निजां कादाचित् कतया विशङ्क्य बहुशो। वैसद्यमुद्रागुणः। श्रीकामाक्षी तदीयसङ्गमकलामन्दीभवत्कौतुकसातत्येन तव स्मिते वितनुते स्वैरासना वासनाम्। इन्धाने भववीतिहोत्रनिवहे कर्मौघचण्डानिल प्रौढीम्नां बहुलीकृते निपतितं सन्तापचिन्ताकुलम्। मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षी तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः। भाषाया रसनाघ्रकेलनजुषः शृङ्गारमुद्रासखी लीलाजातरते सुखेन नियम स्नानाय मेनात्मजे। श्रीकामाक्षी सुधामयीव शिशिरा स्रोतस्विनी तावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी। सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मिता मरधुनि कल्लोलजालेषु ते। नैरन्तर्यमुपेत्य मन्मथमारुर्लोलेषु येषु स्फुटं प्रेमेन्दुप्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः। चेतक्षीरपयोधिमन्थनचलद्रागाख्यमन्थाचल क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधां। स्वादं स्वादमुदीतकौतुकरसा नेत्रत्रयी साङ्करी श्रीकामाक्षी निरन्तरं परिणमत्यानन्दबीजीमयी। आलोके तव पञ्चसायकरिपोरुद्दामकौतूहल प्रेङ्कन्मारुतघट्टनप्रचलिताम् आनन्ददुग्धाम्बुधेः। काचिद्वीचिरुदञ्चति प्रतिनवा संवित्प्ररोहात्मिका तां कामाक्षी कविस्वरास्मितमिति व्याकुर्वते सर्वदा। सूक्तिशीलतये किमद्रितनये मन्दस्मिता ते मुहुः माधुर्यागमसम्प्रदायमधवा सूक्तेर्नु मन्दस्मितम्। इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमी। श्रीकामाक्षी न पारमाद्यसरणि स्फूर्तौ निधत्ते पदम्। क्रीडालोलकृपासरोरुहमुखी सौदाङ्गणेभ्यः कविश्रेणीवाक्परिपाटिकामृतझरी सूतीगृहेभ्यः शिवे। निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षी मनोज्ञमन्दहसितः ज्योतिष्कणेभ्यो नमः। आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छिविम्। कामाक्ष्या मृदुलस्मितां सुलहरि ज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयीम् आरोहत्यपवर्गसौधवलभीम् ఆనందవీచీమయీం. మూకపంచశతిలో మందస్మిత శతకం సంపూర్ణం. జయ జయ జగదంబ శివే జయ జయ కామాక్షి జయ జయాద్రిసుతే జయ జయ మహేశదయితే జయ జయ చిద్గగన కౌముదీధారే జయ జయ జగదంబ శివే జయ జయ కామాక్షి. అందరికీ నమస్కారం. నా పేరు నాగవరపు లలిత. ఢిల్లీలో మా గురువుగారైన శ్రీమతి సరస్వతి గారి దగ్గర మూకపంచసతి నేర్చుకున్నాను. రాగయుక్తంగా నేర్పారు. నాకు నేర్చుకోవడానికి సుమారు 1.5 సంవత్సరముల కాలం పట్టింది. మూకశంకరులు చెప్పిన మూకపంచసతి కావ్యంలో 5 శతకాలలో ఉన్న 508 శ్లోకాలను చాలా ప్రయాసతో చిరంజీవి లక్ష్మీ సౌభాగ్యవతి రామసీత గూడ 10 వీడియోలుగా తయారు చేసి అందరూ నేర్చుకునే విధంగా యూట్యూబ్లో అప్లోడ్ చేసింది. తను కెనడాలో ఉంటుంది. తనకు మన గ్రూప్ సభ్యులందరి తరపున అనేక ధన్యవాదములు మరియు శుభాశీస్సులు. మానసిక సమస్యలకి మూకశంకరులు చెప్పిన ఈ శ్లోకాలు ఔషధంలా పనిచేస్తాయి. సాక్షాత్తు అమ్మవారే మూకశంకరుల చేత ఈ దివ్య స్తుతుల్ని పలికించడంతో ఇందులోని శ్లోకాలు మంత్రాల్లా పనిచేస్తాయని భక్తుల విశ్వాసం. ఇంతటి మహిమాన్వితమైన ఈ శ్లోకాలను పఠించి శ్రీ కామాక్షిదేవి దివ్యానుగ్రహం పొందుదాము. శ్రీ కామాక్షిదేవికి జై.